ओम। अथ द्विचत्वारिंशत् सर्गः। ततः पक्षिनिनादेन वृक्षभङ्गस्वनेन च बभूवुस्त्राः सम्भ्रान्ताः सर्वे लङ्कानिवासिनः विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणः रक्षसां च निमित्तानि क्रूराणि प्रतिपेदिरे। ततो गतायां निद्रायां राक्षस्योऽभिकृतानाः तद्वनं ददृशुर्भग्नं तं च वीरं महाकपिं सता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकारसु महद्रूपं राक्षसीनां भयावहं ततस्तं गिरिसङ्काशमतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा पप्रच्छुरजनकात्मजाम् कोऽयं कस्य कुतो वायं किं निमित्तमिहागतः कथं त्वया सहानेन संवादः कृत इत्युत आचक्ष्वनो विशालाक्षि मा भूत्ते सुभगे भयं संवादमसि तापाङ्गे त्वया किं कृतवानयम् अथाब्रवीत्तदा साध्वी सीता सर्वाङ्गसुन्दरी रक्षसां भीमरूपाणां विज्ञाने मम का गतिः यूयमेवाभिजानीत योऽयं यद्वा करिष्यति अहिरेव ह्यहेः पादान् विजानाति न संशयः अहमप्यस्य भीतास्मि नैनं जानामि कोऽन्वयं वेद्मि राक्षसमेवैनं कामरूपिणमागतं वैदेह्यावचनं श्रुत्वा राक्षस्यो विद्रुता दिशः स्थिताः काश्चिद्गताः काश्चिद्रावणाय निवेदितुम् रावणस्य समीपे तु राक्षस्यो विकृतानाः विरूपं वानरं भीममाख्यातुमुपचक्रमुः अशोकवनिका मध्ये राजन् भीमवपुः कपिः सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः न च तं जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्ठा निवेदयितुमिच्छति वासवस्य भवेद्दूतो दूतो वै श्रवणस्य वा प्रेषितो वापि रामेण सीतान् वेषणकाङ्क्षया तेन त्वद्भुतरूपेण यत्तत्तव मनोहरं नानामृगगणाकीर्णं प्रमृष्टं प्रमदावनं न तत्र कश्चिदुद्देशो यस्तेन न विनाशितः यत्र सा जानकी सीता स तेन न विनाशितः जानकी रक्षणार्थं वा श्रमाद्वा नोपलक्ष्यते अथवा कश्रमस्तस्य सैव तेनाभिरक्षिता चारुपल्लवपुष्पाढ्यं यं सीता स्वयमास्थिता प्रवृद्धशिंशपा वृक्षः स च तेनाभिरक्षितः तस्योग्ररूपस्योग्रं त्वं दण्डमज्ञातुमर्हसि सीता सम्भाषिता येन तद्वनं च विनाशितं मनः परिगृहीतां तां तव रक्षो गणेश्वर कः सीतामभिभाषेत यो न स्यात्त्यक्तजीवितः राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः हुताग्निरिव जज्वालकोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नश्रुबिन्दवः दीप्ताभ्यामिव दीपाभ्यां सार्चिषस्नेहबिन्दवः आत्मनः सदृशान् क्षूरान् किंकरां नाम राक्षसान् व्यादिदेशमहातेजा निग्रहार्थं हनूमतः तेषामशीतिसाहस्रं किङ्कराणां तरस्विनां निर्ययुर्भवनात्तस्मात्कूटमुद्गरपाणयः महोदरा महादंष्ट्रा घोररूपा महाबलाः युद्धाभिमनसः सर्वे हनुमद्ग्रहणोन्मुखाः ते कपिं तं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगाः पतङ्गा इव पावकं ते गदाभिर्विचित्राभिः परिघैः काञ्चनाङ्गदैः आजघ्नुर्वानरश्रेष्ठं शरैश्चादित्यसंनिभैः मुद्गरैः पट्टसैः शूलैः प्रासतो वरशक्तिभिः परिवार्य हनूमन्तं सहसा तस्थुरग्रतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभः क्षिता वा विध्यलाङ्गूलं ननाद च महास्वनं स भूत्वा सुमहाकायो हनुमान् मारुतात्मजः धृष्टमास्फोटयामास लङ्कां शब्देन पूरयन् तस्यास्फोटितशब्देन महता चानुनादिना पेतुर्विहङ्गा गगना दुच्चैश्चेदमघोषयत्
जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कोसलेन्द्रस्य रामस्याक्लिष्टकर्मणः हनुमाच्छत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिषतां सर्वराक्षसां तस्य सन्नादशब्देन ते भवन्भयशङ्किताः ददृशुश्च हनूमन्तं सन्ध्यामेघमिवोन्नतं स्वामिसन्देशनिःशङ्कास्ततस्ते राक्षसाः कपिं चित्रैः प्रहरणैर्भीमैरभिपेतुः सहस्रशः सतैः परिवृतः शूरैः सर्वतः स महाबलः आससादाय सम्भीमं परिघं तोरणाश्रितं सतं परिघमादाय जघान च निशाचरान् सपन्नगमिवादाय स्फुरन्तं विनतासुदः विचचाराम्बरे वीरः परिगृह्य च मारुतिः सहत्वा राक्षसान् वीरान् किङ्करान् मारुतात्मजः युद्धकाङ्क्षी पुनर्वीरस्तोरणं समुपाश्रितः ततस्तस्माद्भयान्मुक्ताः कतिचित्तत्र राक्षसाः निहतान् किङ्करान् सर्वान् रावणायन्यवेदयन् स राक्षसानां निहतं महद्बलं निशम्य राजा परिवृत्तलोचनः समाधिदेशाप्रतिमं पराक्रमे प्रहस्तपुत्रं समरे सुदुर्जयम् ॐ इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे किङ्करनिषूदनं नाम द्विचत्वारिंशत् सर्गः ॐ